यथाश्वमेकः क्रतुराट् देवानां च यथा हरिः। स्तवानामपि सर्वेषां तथा सप्तशती स्तवः। यज्ञ सबमे जेना अश्वमेघ यज्ञ के सर्वश्रेष्ठ मानल जाइत अछि। देवता मे जेना भगवान विष्णु के सर्वश्रेष्ठ देव मानल जाइत अछि, तहिना विभिन्न शास्त्र पुराण मे उपलब्ध स्तुति सबमे दुर्गा सप्तशती के सर्वश्रेष्ठ स्तुति मानल जाइत अछि। शृणु देवि प्रवक्ष्यामि कलौ सर्वेष्टसाधनं मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते। ॐ अस्य श्रीदुर्गासप्तशतीश्लोकमन्त्रस्य नारायण ऋषिः अनुष्टुप् छन्दः श्रीमहाकाली महालक्ष्मी महासरस्वत्यै देवताः श्रीदुर्गाप्रीत्यर्थं सप्तश्लोकी दुर्गापाठे विनियोगः। ॐ ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तये स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते। रोगान् शेखान् अपहंसि तुष्टा रुष्टा त्वकामान् सकलान् अभीष्टान् त्वामाश्रितानां विपन्नराणां त्वामाश्रिता ह्याश्रयतां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यस्मद्वैरिविनाशनम्। ॐ ऐं ह्रीं क्लीं चामुण्डाय विचे ॐ ग्लौं क्लीं ॐ ग्लौं हुं क्लीं जुं सः ज्वाल ज्वाल ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डाय विचे ज्वल हं सं लं छं फट् स्वाहा। नमस्ते मन्त्ररूपिण्यै नमस्ते मधुमर्दिनी नमः कैटवारिण्यै नमस्ते महिषार्दिनी नमस्ते शुभहन्त्रे च निशुम्भासुरघातिनी जागृतं हि महादेवी जपं सिद्धिं कुरुष्व मे। ऐंकारी सृष्टिरूपायै ह्रींकारी प्रतिपालका क्लींकारी कामरूपिण्यै बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चावयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धुं धुर्जटेः पत्नीं वां वीं वुं वागीश्वरी क्रां क्रीं क्रूं कालिका देवी सां सीं सूं मे शुभं कुरु। हुं हुं हुंकाररूपिण्यै जं जं जम्भनादिनी भ्रां भ्रीं भ्रूं भैरवी भद्रे भवान्यै ते नमो नमः। ॐ अं कं चं टं तं पं यं सं वीं दुं ऐं वीं हं छं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरु मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनं सप्तशतीं पठेत् नो तस्य जायते सिद्धिररण्ये रोदनं यथा। ॐ दुर्गा दुर्गार्ति शमने दुर्गापदे निवारणे दुर्गमछेदने दुर्गसाधने दुर्गनाशने दुर्गतोद्धारणे दुर्गनियंत्रे दुर्गमा बहादुर्मज्ञानदा दुर्गदैत्यलोकदवानला दुर्गमा दुर्गमा लोका दुर्गमात्मस्वरूपिणी दुर्गमार्पदा दुर्गम विद्या दुर्गमाश्रिता दुर्गम ज्ञान संस्थाना दुर्गम ध्यान वासिनी दुर्गमोहा दुर्मगा दुर्मार्थ स्वरूपिणी दुर्गमासुरसानंत्री दुर्गमायुध धारिणी दुर्गमांगी दुर्मता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गदारिणी नामावली मीमांगयस्तु दुर्गाया ममानवः। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मां क्षमस्व परमेश्वरि। आह्वानं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरि। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत् पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वं जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद् विस्मृतेर्भ्रान्त्या यन्नूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्माता सहितानन्दविग्रहे ज्ञानार्चामिमां प्रीत्या प्रसीद परमेश्वरी गुह्यात् गुह्य गोप्त्री त्वं ज्ञानस्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। खड्गं चक्रगदेषु चापपरिधाञ्छुलं भुशुण्डिं शिरः शङ्खं सन्धतिं करे स्त्रीनयनं सर्वाङ्गभूषावृतां नीलास्म्यद्योतिमास्य पाददशकां सेवे महाकालिकां। यामस्तौतु स्वपिते हरो कमलजो हन्तुं मधुं कैटभ अक्षस्त्रपरशुं गदेशकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्जचर्मजलजं घण्टां सुराभाजनं शूलं।